भारतमस्माकं मातृभूमि। वयं सर्वे भारतीया भ्रातरः भगिन्यः च अस्माकं मातृभूमि प्राणेभ्योऽपि प्रियतरा अस्ति। अस्या समृद्धो विविधसंस्कृतौ च अस्माकं गर्वः अस्ति। वयम् अस्य सुयोग्या अधिकारिणः भवितुं सदा प्रयत्नं करिष्यामः। वयं स्वमातापितरौ शिक्षकानां गुरुजनानां च आदरं करिष्यामः। सर्वे च सहशिष्टतया व्यवहारं करिष्यामः। वयं स्वदेशं देशवासिनं च प्रति कृतज्ञतया वर्तितुं प्रतिज्ञां कुर्मः। तेषां कल्याणे समृद्धौ च सुखं निहितमस्ति। जय तु भारतं, जय तु संस्कृति।